ओम नमो भगवते वासुदेवाय। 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 धृतराष्ट्र उवाच धृतराष्ट्र उवाच धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा। आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मोम्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मोम्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मोम्। व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्। पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः। सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः। पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः। पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत्। सघोषो धार्तराष्ट्राणां हृदयानि विदारयत्। सघोषो धार्तराष्ट्राणां हृदयानि विदारयत्। नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः। प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्यम् इदमाह महीपते। ऋषिकेशं तदा वाक्यम् इदमाह महीपते। ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत। सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत। सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत। यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान्। यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान्।
यावदेता निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् ययेते अत्र समागताः योत्स्यमानानवेक्षेऽहं ययेते अत्र समागताः योत्स्यमानानवेक्षेऽहं ययेते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच संजय उवाच संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत एवमुक्तो ऋषिकेशो गुडाकेशेन भारत एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीक्षिताम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् कृपया परयाविष्टो विषीदन्निदमब्रवीत् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति सीदन्ति मम गात्राणि मुखं च परिशुष्यति सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते वेपतुश्च शरीरे मे रोमहर्षश्च जायते वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव निमित्तानि च पश्यामि विपरीतानि केशव निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च तैमे अवस्थिता युद्धे प्राणान् त्यक्त्वा धनानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः आचार्य पितरः पुत्रास्तथैव च पितामहाः आचार्य पितरः पुत्रास्तथैव च पितामहाः मातुला श्वशुरा पौत्राः श्यालाः सम्बन्धिनस्तथा मातुला श्वशुरा पौत्रा श्याला सम्बन्धिनस्तथा मातुला श्वशुरा पौत्रा श्याला सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो मही कृते अपि त्रैलोक्यराज्यस्य हेतो किं नो मही कृते अपि त्रैलोक्यराज्यस्य हेतो किं नो मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन
निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव स्वजनं हि कथं हत्वा सुखिनः स्याम माधव स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च शङ्करो नरकायैव कुलघ्नानां कुलस्य च शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम नरके नियतं वासो भवतीत्यनुशुश्रुम नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयम् अहो बत महत्पापं कर्तुं व्यवसिता वयम् अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्ररणे हन्युस्तन्मे क्षेमतरं भवेत् धार्तराष्ट्ररणे हन्युस्तन्मे क्षेमतरं भवेत् धार्तराष्ट्ररणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच सञ्जय उवाच सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः विसृज्य सशरं चापं शोकसंविघ्नमानसः विसृज्य सशरं चापं शोकसंविघ्नमानसः हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे